ततः खरनाम संवत्सरे वसंतर्तौ चैत्रमासे सितपक्षे षष्ठ्यां तिथौ अनंतलक्ष्म्यंब सकल सद्गुणोपेतं सकलानंदकरं पुत्रं प्रासोष्ट। सः पुत्रः स्वावलोकनेनैव सर्वेषामपि जनानां चेतांसि प्रसादयन् आसीत्। तस्य सीतारामाञ्जनेयः इति नाम अकारि। सीतारामाञ्जनेयः बाल्ये एव एकस्यापि क्षणस्य वैयर्थ्यम् असहमानः, सर्वदापि भगवत्स्मरणेन सत्कार्यकरणेन च सर्वेषां जनानाम् आदरपात्रं बभूव। स्वल्पे एव वयसि संस्कृतभाषया दोषलेश अस्पृष्टया भाषमाणः सर्वानपि संस्कृतानुरागिणो जनान् विदुषश्च व्यस्मापयत्। ततः सीतारामाञ्जनेयः उपनयन संस्कारमवाप्य प्रत्यहं भगवतीं गायत्रीम् उपासीनः, वेदम् अधीयानः, मातापितरौ शुश्रूषमाणः, सर्वेषामपि जनानाम् आदरपात्रम् आसीत्।